नमो नमः। पूर्वं वयं त्रिभुजे क्षेत्रफलानयने करणसूत्रं दृष्टवन्तः। अद्य तस्य द्वितीयम् उदाहरणं पश्यामः। श्लोकं वदामि। ददश सप्तदश प्रमौ भुजौ त्रिभुजे यत्र नवप्रमामहि अवधेवदलम्बकं तथा गणितं गाणितिकाशु तत्र मे। यत्र त्रिभुजे दश तथा सप्तदश प्रमौ भुजौ एवं किञ्चित् क्षेत्रमस्ति। ऋणाबाधोदाहरणम् इति कथ्यते। अत्र आबाधयोः ऋणं कृतम् अस्ति। तद् यत्र नो चेत् कथं भवति, एवं भुजः भवति तथा आबाधयोः योगः इति भूमिः भवति। अत्र आबाधयोः ऋणम् इति भूमिः अस्ति। तर्हि अत्र सप्तदश दश प्रमौ भुजौ तथा मही नवमिता। तत्र अवधे लम्बकं लम्बः कुत्र पतेत्? अत्र। तथा गणितं च मे, गणितं नाम क्षेत्रफलं च मे आशु। तर्हि अत्र त्रिभुजे भुजयोः योगः, अत्र एतयोः योगः 27 गुणितं 7 गुणितं 9 एतत् लब्धं। तद् भूः ऊनमितं तदत्र 6 15 आबाधे स्यात्। नाम इतः लम्बपर्यन्तं यदस्ति तद् 15 अस्ति। तथा एतस्मात् भुजादारभ्य लम्बपर्यन्तं यदस्ति तत् 6 इति मानन्तु। तावत् 6 तथा यद् एतावत् अस्ति तद् 15 इति। तर्हि स्वाबाधः भुजकृत्योरन्तर्मूलं नाम अत्र मूलं दशानां वर्गः षण्णां वर्गः अत्र 8 इति लम्बो। अत्र लम्बः 8। तर्हि 8 गुणितं 9 अर्धं 4। एतद् अस्माकं क्षेत्रफलं लब्धम्। तर्हि अद्य अस्माकं त्रस्रक्षेत्रं समाप्तम्। अग्रिमपर्याये वयं चतुरस्रक्षेत्रं प्रारप्स्यामः। नमो नमः।